ॐ नमो भगवत्यै महादेव्यै। अथ देवीस्तव प्रारभ्यते। माता पुनस्तव मनोरमदर्शनेन लब्धं प्रभूतसुखमाद्य जगज्जनेन शक्त्या विनाशितचरा चरघोरपीडे भक्त्या त्वदीयकमनीय पदाब्जमीडे संश्रूयते स्तवनपूजनमन्त्रघोष संजायते सकलचेतसि दिव्यघोषः। मातु हि मृण्मयतनो रतिशोभनीया या दर्शनाथ जनलोचनलोभनीया। त्वं क्रूरघोरमहिषा सुरनाशकर्त्री दुर्दान्तदुश्चरितशुम्भ निशुम्भहन्त्री। त्वं चण्डमुण्डमदमर्दनकर्मदक्ष्या दुष्टाबलिदमनसज्जनतोऽसलक्ष्या। तस्मात् जगज्जननि ते महती प्रतिष्ठा भक्त्या त्वदीयपदवन्दनबद्धनिष्ठा सन्तः स्मरन्ति भवतीं सततं निविष्टा ध्यायन्ति तापसगणा वनसन्निविष्टाः। प्रागेव कौणपकुलं विनिहत्य युद्धे क्रान्तासि किं भुवनमात रुदारबुद्धे। ज्ञात्वापि मन्दचरितानि तु तत्कृतानि तृष्णीं कथं कथय किं तिष्ठसि हा मृडानि। भूरेव सम्प्रतमयं विपिनायमाना यस्यां जनावतपसो प्रकृतिं दधाना। निघ्नन्ति मानवगणान् धृततीक्ष्णशस्त्रा हा हन्त दुर्बलतमाः किल जे समस्ताः। जे जे हतादितिसुता स्तव कोपदृष्ट्या शैलेन्द्रभेदकभया नकबाणवृष्ट्या। ते तेद्य सूक्ष्मवपुषा जनचेतनस्था हन्तुं हितान् भव भवानी कृपाणहस्ता। हन्तुं हितान् भव भवानी कृपाणहस्ता। कामादितो सरहिता तनयान् विधातुं तेभ्यश्च पुष्कलसुखानि पुनः प्रदातुं। किं नेहसे गिरिसुते करुणाद्रचित्ते लुप्ता प्रगाढममता जगदम्ब किन्ते। याचे कृपामयि कृपामयि तेषु तेषु पापान्धकार परिपूर्ण पथाध्वगेषु। मातर्भवानि भवनैव च तेषु वामा माता हि सन्ततसुता सुतभव्यकामा सुतभव्यकामा। देवी क्षमामयि सुतान् विनीतान् क्षमस्व मातर्दयामयि भया कुलितान् दयस्व। सर्वाणि सर्वहृदयेषु मुदा निसीद दुर्गे पदाश्रितजनेषु सदा प्रसीद। दुर्गे पदाश्रितजनेषु सदा प्रसीद। दुर्गे पदाश्रितजनेषु सदा प्रसीद। दुर्गास्तवं सम्पूर्णं दुर्गास्तवं महादेव्याः चरणे समर्पयामि। श्रीदेव्यार्पणमस्तु।